वाल्मीकीय रामायणं वालकांडं अथ अष्टाविंशः सर्गः। प्रतिगृह्य ततोस्त्राणि प्रहिष्ट वदनः शुचिः गच्छन्नेव च काकुत्स्थो विश्वामित्र मथाब्रवीत् गृहीतास्वस्मि भगवन् दुराधर्षः सुरैरपि अस्त्राणां त्वहिमिच्छामि संहारान् मुनिपुङ्गव। एवं ब्रुवति काकुत्स्थे विश्वामित्रो महातपः संहारान् व्याजहाराथ धृतिमान् सुब्रतः शुचिः सत्यवन्तं सत्यकीर्तिं धृष्टं रभसमेव च प्रतिहारतरं नाम पराङ्मुखमगाम्मुखं लक्ष्यालक्ष्याभिमौ चैव दृढानाभसुनाभकौ दशक्षाशतवक्त्रौ च दशशीर्षशतोदरौ पद्मनाभमहानाभौ दुन्धुनाभस्वनाभकौ ज्योतिषं स्वकुणं चैव नैरास्य विमलाबुभौ योगं धरविनुद्रौ च दैत्यप्रमथनौ तथा शुचिबाहुर्महाबाहुर्निष्कलिर्विरुचस्तथा सार्चिमालिधृतिमाली वृत्तमान् रुचिरस्तथा पितृः सोमनश्चैव विधूतमकराबुभौ परवीरं रतिं चैव धनधान्यौ च राघव कामरूपं कामरुचिं मोहमावरणं तथा जृम्भकं सर्पनाथं च पन्थानावरुणौ तथा कृशास्वतनयान् राम भास्वरान् कामरूपिणः प्रतिच्छ मम भद्रं ते पात्रभूतोऽसि राघव। बाढमित्यैव काकुत्स्थ प्रहिष्टेनान्तरात्मना दिव्यभास्वरदेह्याश्च मूर्तिमन्तः सुखप्रदः केचिदङ्गारसदृशः केचिद्धूमोपनास्तथा चन्द्रार्कसदृशः केचित् प्रहाञ्जलिपुटास्तथा रामं प्राञ्जलयो भूत्वा ब्रुवन् मधुरभाषिणः इमे स्म नरसार्दूल साध्वी किं करवामते गम्यतामिति तानाः यथेष्टं रघुनन्दनः मानसः कार्यकालेषु साहाय्यं मे करिष्यथ अथ ते राम मामन्त्र्य कृत्वा चापि प्रदक्षिणम् एवमस्वीति काकुत्स्थ मुक्त्वा जग्मुर्यथागतं स च तान् राघवौ ज्ञाता विश्वामित्रं महामुनिं गच्छन्वेबाथ मधुरं श्लक्ष्णं वचनमब्रवीत् किमे तन्मेघसङ्कासं पर्वतस्या विदूरतः वृक्षखण्डमितो भाति परं कौतहलं हिमे दर्शनीयं मृगाकीर्णं मनोहरमतीव च नानाप्रकारैः शकुनैर्वल्गुभासैरलङ्कृतं निःसृतास्मो मुनिश्रेष्ठ निःसृताः स्मो मुनिश्रेष्ठ कान्ताराद् रोमहर्षनात् अनया त्वावगच्छामि देशस्य सुखवत्तया सर्वं मे संस भगवन् कस्याश्रमपदं त्विदं सम्प्राप्ता यत्र ते पाप ब्रह्मज्ञा दुष्टचारिणः तव यज्ञस्य विघ्नाय दुरात्मानो महामुने भगवंस्तस्य कौ देशः सा यत्र तव याज्ञिकी रक्षितव्या क्रिया ब्रह्मन् मया बध्याश्च राक्षसः एतत् सर्वं मुनिश्रेष्ठ श्रोतुमिच्छाम्यहं प्रभो। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टाविंशः सर्गः।